નમસ્તે વિદ્યાર્થી મિત્રો, આજે વાત કરવી છે ધોરણ 7 અને વિષય સંસ્કૃતના દ્વિતીય સત્રના ચેપ્ટર નંબર 5 યોજક તત્ર દુર્લભના સ્વાધ્યાયનું સંપૂર્ણ સોલ્યુશન કરીશું। એ પહેલાં ચેનલની અંદર પ્રથમ વખત આવ્યા છો તો વિદ્યાર્થી મિત્રો ચેનલને ખાસ સબસ્ક્રાઈબ કરવા નમ્ર વિનંતી છે। સ્વાધ્યાયનો પહેલો પ્રશ્ન છે, નીચેના શબ્દનું મોટેથી ઉચ્ચારણ કરો। ઉષ્ટ્ર ભ્રાતઃ, વક્રઃ, चंचुः, लज्जा, पुच्छम, दृष्ट्वा, स्वस्यं, ग्रीवा, शक्नोति, स्वामी भक्तः, अमंत्राक्षरम, मूलमनौषधम, योजकस्त। प्रश्न नंबर 2, पाठ वाँचीने नीचेना प्रश्नों उत्तर संस्कृत में तमारे आपवाना रहेशे। उष्ट्रः स्वभावेन कीदृश अस्ति? तो उष्ट्रः स्वभावेन वक्रः अस्ति। उष्ट्रः वृक्षस्य उपरि के पश्यन्ति? तो उष्ट्रः वृक्षस्य उपरि एकं शुकं पश्यन्ति। उष्ट्रः शुकाय किं कथयति? उष्ट्रः शुकाय कथयन्ति, हे शुक, तव चंचुः वक्रा अस्ति। कस्य पुच्छं वक्रम अस्ति? तो कुक्कुरस्य पुंछः वक्रम अस्ति। क मनुष्यवाणी वक्तुं शक्नोति? कस्य ग्रीवा वना? तो शुकः मनुष्यवाणीन वक्तुं शक्नोति, बकस्य ग्रीवा वक्रा च। क मरुभूम्याय नृपः अस्ति? तो उष्ट्रः मरुभूम्याय नृपः अस्ति। कस्य स्वामी भक्तिः प्रचलिता? कुक्कुरस्य स्वामी भक्तिः प्रचलिता। नीचे आपेला विधानोनी सामे आपेला बॉक्स में पाठना आधारे जो साचुं होय तो आम अने खोटुं होय तो न लखो। शुकः स्वभावेन वक्रः अस्ति तो न। शुकस्य चंचुः वक्रा अस्ति तो आमः। बकः मनुष्यवाणीन वक्तुं शक्नोति तो आवशे न। शुकस्य एकाग्रता प्रचलिता अस्ति तो न। उष्ट्र मरुभूम्याय नृपः अस्ति तो आवशे आम। कोष्टक में आपेला जे शब्दों छे तेनो उपयोग करी तमारे वाक्य बनाववानुं छे। उदाहरण आप्युं छे, उष्ट्र वने अटती। विद्यार्थी मित्रों, अहीं उष्ट्र वने अटती तो एनो आपणे उपयोग करीने अ, ब अने क त्रणेयनो उपयोग करीने एक वाक्य बनाव्युं छे। बीजुं वाक्य बनावीशुं, शुकः जलं पिबति, अहं मोदकं खादामि, किशनः पुस्तकं पठति, माला लज्जाम् अनुभवति। प्रश्न नंबर 5, उदाहरण मुजब वाक्य बनावो। विराजः कृशः किन्तु शक्तिमान् अस्ति। अमिता शिशुः किन्तु निर्भया अस्ति। नीमवृक्ष तिक्तः किन्तु गुणकारी अस्ति। मृगणाल्य लघुः किन्तु स्वच्छः अस्ति। पर्वतः दूरे किन्तु रमणीय अस्ति। कोकिलः कृष्णः किन्तु मधुरभाषी अस्ति। उदाहरण मुजब तमारे विधान बनाववाना छे। एषः बकः एकाग्रता, तो एषः बकः तस्य एकाग्रता प्रचलिता। एषः शुकः तस्य मनुष्यवाणी प्रचलिता। एषः कुक्कुरः तस्य स्वामी भक्ति प्रचलिता। स राष्ट्रपिता तस्य संकल्प शक्तिः प्रचलिता। सा शिक्षिका तस्या कार्यनिष्ठा प्रचलिता। स छात्रालय तस्य व्यवस्था प्रचलिता। प्रश्न नंबर 7, तमारा शिक्षक के जे शब्द बोले ते ध्यानथी सांभळीने तमारी नोटबुक में लखो। तमारा शिक्षक ने तपासवा आपो अथवा तमारा सहपाठी पासे तपास करावो। जो भूल होय तो फरीथी भूल न थाय तेनी तकेदारी राखो। तमारी नोटबुक में ऊँटનું चित्र દોરી તેમાં રંગ પૂરવાના છે। તો વિદ્યાર્થી મિત્રો, તમને મનગમતો ઊંટ આ પ્રકારે તમે દોરી શકો છો। વિદ્યાર્થી મિત્રો, આગળ પુનરાવર્તન એકનું સોલ્યુશન મેળવવા માટે
અહીં આપેલી એન્ડ સ્ક્રીન ઉપર ક્લિક કરીને તમે સોલ્યુશન મેળવી શકો છો.